प्रभावपद्धति श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम् उन्नतानामवनतिः नतानां यत्र चोन्नतिः निःशेषमम्बरतलं यदि पत्रिका स्यात् सप्तार्णवी यदि समेत्यमशी भवित्री वक्ता सहस्रवदनः पुरुषः स्वयं चेत् लिख्येत रङ्गपतिपादुकयोर्प्रभावः वेदोपबृंहणकुतूहलिना निबद्धं विश्वम्भराश्रुतिभवेन महर्षिणा यत् व्यासेन यच्च मधुसूदनपादरक्षे द्वे चक्षुषी त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशुद्धधियो यतावत् रामायणे रघुपुरन्दरपादरक्षे सश्वत्प्रपञ्चितमिदं परयैव वृत्त्या संक्षेपविस्तरदशासु तवानुभावम् अल्पश्रुतैरपि जनैरनुमीयसे त्वं रङ्गेशपादुनियतं निगमोपगीता सारं तदर्थमुपबृंहयितुं प्रणीतं रामायणं तव महिं नियतः प्रमाणम् तिष्ठन्तु श्रुतयस्ततोऽपि महितं जागर्ति तत्पादुके तत्तादृक्प्रतनाय तावकगुणग्रामाय रामायणम् यस्यासीदरविन्दसम्भववधू मञ्जीरसिञ्जारव स्पर्धा दुर्धरपादबद्धपणितिर्वल्मीकजन्मा कविः भक्तिप्रह्वपुरप्रभञ्जनजटा वाटीसनीडस्फुरच्छूडारग्वदवासना परिमळस्त्याने स्तुमः पादुके रङ्गक्षोणिमृदङ्घ्रिपद्मयुगळी पूर्णप्रपत्तेः फलं निश्चिन्वन्ति विपश्चितः शमदना नित्यं यदुत्तंसनं मातर्माधवपादुके तव गुणान् कस्तोतुमस्तोकदीः कोटीरेषु यदर्पणप्रणयिनां सेवाक्षणे स्वर्गिनाम् अन्योन्यं क्षिपतामहं प्रथमिका सम्मर्दकोलाहलं विश्वक्सेन विहारवेत्रलतिका कम्पश्चिराल्लुम्पति योषिद्भूतदृशन्त्यपोडशकटस्तेमाणि वैमानिक श्रोतस्विन्युपलम्बनानि वसितोदञ्जत् परीक्षन्ति च दूत्यादिष्वपि दुर्वचानि पदयोः कृत्यानि मत्वेव यत् दत्ते तत्प्रणयं तदेव चरणत्राणं वृणे रङ्गिनः वन्दे तन्मधुकैटभारिपदयोर्मित्रं पदत्रद्वयं यत्तद्भक्तिभरानतेन शिरसा यत्र क्वचिद् बिभ्रति द्वित्रब्रह्मविनाडिकावधिपदौ यत्यासशङ्काभरत्रासोत्कम्प दशाविसंस्तुलधृतिस्त्रैविष्टपाणां गणः पद्माकान्तपदान्तरङ्गविभवो दृक्तं पदत्रं भजे यद्भक्त्या नमतां त्रिविष्टपसतां चूडापदेष्वर्पितो नित्यापीतनकेन्दुदीदिति सुधा सन्दोहमुच्चैर्वमति अन्तर्नो नममान्तमन्ति कलसत् शेषापटच्छद्मना
तद्विष्णोः परमं पदत्रयुगलं त्रय्यन्तपर्यन्तगं चिन्तातीतविभूतिकं वितरतु श्रेयांसि भूयांसि नः यद्विक्रान्तिदशासमुत्थितपदप्रस्यन्ति पादस्विनी सख्येनेव सदा न तस्य तनुते मौळौ स्थितिं शूलिनः अम्बुन्यम्बुनिदेरणन्यगतिभिर्मीनैकियद्गम्यते क्लेशेनापि कियद्व्यलङ्गिरभसोत्तुङ्गैः प्लवङ्गेश्वरैः विज्ञाता कियती पुनः क्षितिभृतामन्तेन गम्भीरता किं तैः केशवपादुका गुणमहाम्बोधेस्तटस्था वयं पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अविदितपरिपाकं चन्द्रमुत्तंसयन्ते परिणतभुवनं तत् पद्ममध्यासते वा सकृदपि किल मूर्ध्ना शार्ङ्गिनः पादुके त्वां मनुवहन्तं देहबन्धौ व्यपाये उपचरति यतार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यो जोषमास्ते कृतान्तः पदसरसिजमेतत् पादुके रङ्गभर्तुः प्रतिनिधिपदवीं ते गाहते स्वेन भूम्ना तदितमपरदा चेत् तिष्ठतस्तस्य नित्यं कथमिव विदितार्तास्त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणां चोदितानां त्वदवधि विनिवेशं नाधिगन्तुं क्षमाणां परिहसति मुरारेर्पादुके बालिशानां पशुवध परिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजित्पादरक्षे नमति महति देवेनाकसिन्धोर्विशीर्णाः मुहुरहिपतिचूडामौळिरत्नाभिघातात् परिणतलगिमानः पादसामूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौळिदेशे श्रुतीनां वचसि च सुकवीनां वर्तसे नित्यमेका तदिदमवगतं ते शाश्वतं वैश्वरूप्यं परिसरविणतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरेः पादुके त्वं सुवर्णं कुहकजनविदूरे सत्पथे लब्धवृत्तेः क्वनु खलु विदितस्ते कोऽप्यसौ धातुवादः बलिमतनविहाराद्वर्धमानस्य विष्णोः अखिलमतिपदद्भिर्विक्रमैरप्रमेयः अवधिमनदि गच्छन् पापराशिर्मदीयः समजनिपदरक्षे सावधिस्त्वन्महिम्ना तटभुवि यमुनायास्तस्तुषीयन्निवेशात् वहति निगमशाखा वैभवं नीपशाखा पदकमलमिदं तत्पादुके रङ्गभर्तुः त्वयि भजति विभूतिं पश्य शाखानुशाखां शिरसि विनिहितायां भक्तिनम्रे भवत्यां सपदि तनुभृतस्ताम् उन्नतिं प्राप्नुवन्ति मधुरिपुपदरक्षे यद्वशेनैव तेषाम् अनितरसुलभं तद्धामहस्तापचेयम् सकृदपि भुवनेऽस्मिन् शार्ङ्गिनः पादुके त्वाम् उपनिषदनुकल्पैरुत्तमाङ्गैर्दधानाः नरकमिव महान्तो
नाकमुल्लङ्घयन्तः परिषदि निविशन्ते प्राक्तनानां गुरूणां शमदमगुणदान्तो दन्तवैदेशिकानां शरणमशरणानां मादृशां माधवस्य पदकमलमिदं ते पादुके रक्ष्यमासीत् अनुदयनिधनानाम् आगमानां निदानं परिचितपदपद्मां पादुके रङ्गिनस्त्वां त्रिभुवनमहनीयां सादरं धारयन्तः निजशिरसि निलीनं देवि मन्दारमाल्यं निगमपरिमलैस्ते वासयन्तीव देवाः कनकसरिदनूपे कल्पवृक्षस्य भूष्णोः पदकिसलयलग्ना पादुके मञ्जरी त्वं परिणतिमधुराणां यापलानां सवित्री वहसि निगमबृन्दैः सम्पदं षट्पदानां परिकलयसि चेन्मां पद्मवासा निषेव्ये पदकमलयुगे त्वं पादुके रङ्गभर्तुः अविदितनिगमानां नूनमस्मादृशानाम् अघटितघटनीते शक्तिराविष्कृता स्यात् श्रुतिशतशिरश्चूडापीडे निपीडयितुं क्षमे दुरितसरितामोगानेतान् अमोघविसर्पिणः क्रमपरिणमद्वेदश्रेणीशिखामणिघट्टनाम् अशुणिततले रङ्गक्षोणीभृतो मणिपादुके जगज्जननरक्षणक्षपणसङ्गिनो रङ्गिनः पवित्रतममाद्रिये भगवतः पदत्रद्वयं शिवत्वकरणक्षमत्रिदिवसिन्धुसम्बन्धिनं प्रदाव्यचरणं निजं प्रणितदादि यत्र प्रभुः यदध्वरभुजां शिरः पदयुगं च रङ्गेशितुः दृढं घटयितुं क्षमं भवति शेषशेषित्वतः शिरस्त्रमिदमस्तु मे दुरितसिन्धुमुष्टिन्दयं कदद्वविहति क्षमं किमपि तत्पदत्रद्वयं समुत्क्षिपति चेतसि स्थिरनिवेशिता तावकी मुकुन्दमणिपादुके मुहुरुपासना वासना उदर्कपरिकर्कशान् उपरि पर्वणकर्वितान् अनर्थशतगर्भितान् अमरशम्बलिविभ्रमान् विगाहन्ते रङ्गक्षितिपति पदत्रायिनी सकृत् वहन्तस्त्वामन्तर्विनिहित कुचेलव्यतिकराः मदोद्दामस्तम्भेरमकरटनिर्यन्मधुजरी परीवाह प्रेङ्कद्भ्रमरमुखरामङ्गणभुवम् अधिदैवतमापतत्सु कल्पेषु अधिकारं भजतां पितामहानाम् अभिरक्षतु रङ्गभर्तुरेष करुणाकाचन पादुकामयी नः ध्रुवमिन्द्रियनागशृङ्खला वा निरयद्वारनिवारणार्गला वा अनपायपदादिरोहिणी वा मम रङ्गेश विहारपादुके त्वं शरणागतसार्तवाहशीलां श्रुतिसीमन्दपदप्रसादनार्हाम् अधिरङ्गमुपास्महे मुरारेः महनीयां तपनीयपादुके त्वाम् इह ये भवतीं भजन्ति भक्त्या कृतिनः केशवपादुके नियुक्ताः कथयाम्बतिरोहितं तृतीयं नयनं त्रीणि मुखानि वा किमेषां मधुवैरिपरिग्रहेषु नित्यं
क्षमया त्वं मणिपादुके समेता तदभिक्षमसे न किं परेषां त्रिदशादीश्वरशेखरे निवेशो द्वितयं प्रतियन्ति रङ्गभर्तुः कतिचित् काञ्चन पादुके शरण्यम् अभयान्वितमग्रिमं करं वा भवदीशेखरितं पदाम्बुजं वा वरदाश्वसनेषु पादशब्दं वसुधाश्रोत्रसमुद्भवो मुनीन्द्रः पठति त्वयि पादुके ततस्त्वं नियतं रामपदादभिन्नभूमा मकुटेषु निविश्य दिक्पतीनां पदमेव प्रतिपद्य दैत्यहन्तुः परिरक्षसि पादुके पदं त्वं क्वनु भिद्येत गरीयसां प्रभावः जगदामभिरक्षणे त्रयाणाम् अधिकारं मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नं चरणद्वन्द्वमवैमि रङ्गभर्तुः पदरक्षिणि वत्सलानि कामं रघुवीरस्य पदाम्बुजादपि त्वं यदसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीतातपवारणैः शिरोभिः हरितां पतयो दुरापमन्यैः अनगच्छायमवाप्नुवन्ति भोगम् अपहाय सितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्यो त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति न वा विधेर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गं तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवं प्रतीमः अस्त्रभूषणतयैव केवलं विश्वमेतदखिलं बिभर्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसहधर्मचारिणीं पादुके निखिलपातकच्चिदं त्वामशेष जगदामदीश्वरीं भावयामि भरतादिदेवतां चूडाकपालौ व्यतिशङ्गदोषं विमोचयिष्यन्निव विष्णुपद्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वां त्वयैव नित्यं मणिपादरक्षे राजन्वती सृष्टिरियं प्रजानां स्त्रीराज्यदोषप्रशमाय नूनं निर्दिश्य सेनातविशेषणेन बिभर्षि नित्यं मणिपादुके त्वं विश्वम्भरं धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयं भक्तैरजस्रं भवतीं दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकारां मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमं शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वां मोहादनुत्तंसयतां जनानां मूर्ध्नि स्थिता दुर्लिपयो भवन्ति
प्रशस्तवर्णावळयस्तदीयाः भूमिश्रुतीनां भुवनस्य दात्री गुणैरनन्ता विपुला विभूत्य स्थिरा स्वयं पालयितुं क्षमानः सर्वं सखा शौरिपदावनित्वं स्थैर्यं कुलक्षोनिभृतां विदत्से शेषादयस्त्वां शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वीमहिम्ना मणिपादुके त्वं दैत्यादिपाणां बलिनां किरीटाः निक्षेपनं ते यदीनाभ्यनन्दन् रङ्गेशपादावनिरङ्गदाम्नः सोपानतां प्राप्य वहन्त्यमी त्वां शेषो गरुत्मान् मणिपादपीठी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वम् अन्यादृशां व्योमसदां पदानि त्वय्यायतन्ते यदिदं न चित्रं पादौ मुरारेर्शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गादिपतेश्रितेषु पदावनि त्वामधिगम्य जातं पदं मुरारेरधिदैवतं नः क्षणं सरोजे क्षणपादुके यः कृतादरः किं कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रं ब्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वाम् उह्यन्त ये ते दिवि निर्विघाताः हंसेन नित्यं शरदप्रभासा कैलासगौरेण कगुद्मता वा रुद्रं श्रितो देवगणः स रुद्रः पद्मासनं सोऽपि च पद्मनाभं सत्त्वामनन्तो न पुनस्त्वमन्यो क एष पादावनिते प्रभावः परस्य दाम्नः प्रतिपादनार्हां वदन्ति विद्यां मणिपादुके त्वां यतस्तवैवादिगमे प्रजानां दूरीभवत्युत्तरपूर्वमंहः धन्यामुकुन्दस्य पदानुषङ्गात् दनीयता येन समर्चिता त्वा वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामभ्यधरीकरोति पदेन विष्णु किमुतेतरेषां विसृज्य सङ्गं समुपासते त्वां करोषि तान् किं त्वमपेतकामान् कालेन पादावनि सत्यकामान् अभ्यासयोगेन निगृह्यमानैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदं प्रभावात् अन्वेषयन्त्यागमिकं निदानो मूर्ध्ना ददानां मणिपादुके त्वाम् उत्तंसितं वा पुरुषं भवत्या वदन्ति केचिद् वयमामनामः त्वामेव साक्षात् अधिदैवतं नः मूर्ध्ना सतामधस्तात् उपरि च विष्णोर्पदेन सङ्घटिताम् अदवीयसीं विमुक्तेः पदवीमवयन्ति पादुके भवतीम् इति श्री रङ्गनाथ पादुकासहस्रे
प्रभावपद्धति तृतीया